प्रसन्नाङ्गराजं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यम्। तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रा पवित्रम्। भजे पामरं भावनी नित्यवासं भजे बालभानुप्रभाचारुभासम्। भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासम्। भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम्। भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम्। कृताभीलनादीक्षितक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्थोरुजङ्गम्। वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतम्। चलिद्बालघात्रं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जिजाण्डम्। महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम्। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये। खगानां घनानां सुराणां च मार्गे नटन्तं रमन्तं हनुमन्तमीडे। घनद्रन्तजाम्बारिदम्भोळिधारं गणद्धन्तनिर्धूतकालोग्रदन्तम्। पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम्। महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम्। हरत्यास्तु तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधिस्था प्रगप्तप्रभावः। क्षदद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः। निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीतातिशोकापहारी। समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्गस्तु तामत्यसङ्गः। रमानाथ राम क्षमानाथ राम अशोके सशोकां विहाय प्रहर्षम्। वनान्तार्घनां जीवनं दानवानां विपट्या प्रहर्षात् हनुमान् त्वमेव च। जरा भारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतीपी। भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य। कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं। नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं। नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं। नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मन्त्यः। पतन्नस्ततोऽपि प्रमुक्ताघजालो सदा सर्वदा। रामभक्तिं प्रयाति। प्रसन्नाङ्गराजं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रापवित्रम्। भजे पामरं भावनी नित्यवासं भजे बालभानुप्रभाचारुभासम्। भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासम्। भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम्। भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम्। कृताभीलनादीक्षितक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्थोरुजङ्गम्। वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतम्। चलिद्बालघात्रं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जिजाण्डम्। महासिंहनादाद्विशीर्णत्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम्। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये। खगानां घनानां सुराणां च मार्गे नटन्तं रमन्तं हनुमन्तमीडे। घनद्रन्तजाम्बारिदम्भोळिधारं गणद्धन्तनिर्धूतकालोग्रदन्तम्। पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गलाक्षम्। महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम्। हरत्यास्तु तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधिस्ता प्रगप्तप्रभावः। क्षदद्रोणशैलस्य सारेण सेतुं विना भूस्वयं कः समर्थः कपीन्द्रः। निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीतातिशोकापहारी। समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्गस्तुतामर्त्यसङ्गः। रमानाथ राम क्षमानाथ राम अशोके सशोकां विहाय प्रहर्षम्। वनान्तार्घनां जीवनं दानवानां विपत्या प्रहर्षात् हनुमान् त्वमेव च। जरा भारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतीपी। भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य। कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं। नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं। नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं। नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। नमस्ते सदा पिङ्गलाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मन्थ्यः। पतन्नश्नतोऽपि प्रमुक्ताघजालो सदा सर्वदा रामभक्तिं प्रयाति। प्रसन्नाङ्गराजं प्रभाकाञ्चनाङ्गं जगद्भीतिशौर्यं तुषाराद्रिधैर्यं तृणीभूतहेतं रणोद्वद्विभूतं भजे वायुपुत्रं पवित्रापवित्रम्। भजे पामरं भावनी नित्यवासं भजे बालभानुप्रभाचारुभासम्। भजे चन्द्रिकाकुन्दमन्दारहासं भजे सन्ततं रामभूपालदासम्। भजे लक्ष्मणप्राणरक्षातिरक्षं भजे तोषितानेकगीर्वाणपक्षम्। भजे घोरसङ्ग्रामसीमाहताक्षं भजे रामनामातिसम्प्राप्तरक्षम्। कृताभीलनादीक्षितक्षिप्तपादं घनक्रान्तभृङ्गं कटुस्तोरुजङ्गम्। वियुज्याप्तकेशं भुजाश्लेषिताश्वं जयश्रीसमेतं भजे रामदूतम्। चलिद्वालघात्रं भ्रमचक्रवालं कठोराट्टहासं प्रभिन्नाब्जिजाण्डम्। महासिंहनादाद्विशीर्णित्रिलोकं भजे चाञ्जनेयं प्रभुं वज्रकायम्। रणे भीषणे मेघनादे सनादे सरोषे समारोपणामित्रमुख्ये। खगानां घनानां सुराणां च मार्गे नटन्तं रमन्तं हनुमन्तमीडे। घनद्रन्तजाम्बारिदम्भोळिधारं गणद्धन्तनिर्धूतकालोग्रदन्तम्। पदाघातभीताब्धिभूतादिवासं रणक्षोणिदक्षं भजे पिङ्गळाक्षम्। महाग्राहपीडं महोत्पातपीडं महारोगपीडां महातीव्रपीडाम्। हरत्यास्तु तापेदपद्मानुरक्तो नमस्ते कपिश्रेष्ठ रामप्रियाय। सुधा सिन्धुमुल्लङ्घ्यनादो प्रदीप्तः सुधा चौषधिस्ता प्रगप्तप्रभावः। क्षदद्रोणशैलस्य सारेण सेतुं विना भुस्वयं कः समर्थः कपीन्द्रः। निरातङ्कमाविश्य लङ्काविशङ्को भवानेन सीतातिशोकापहारी। समुद्रान्तरङ्गादिरौद्रं विनिद्रं विलङ्घ्योरुजङ्गस्तुतामर्त्यसङ्गः। रमानाथ राम क्षमानाथ राम अशोके सशोकां विहाय प्रहर्षम्। वनान्तार्घनां जीवनं दानवानां विपट्या प्रहर्षात् हनुमान् त्वमेव च। जरा भारतो भूरि पीडां शरीरे निराधारणारूढगाढप्रतीपी। भवत्पादभक्तिं भवद्भक्तिरक्तिं कुरु श्रीहनुमत्प्रभो मे दयाळो। महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वं निजं राघवस्य। कथं ज्ञायते मादृशे नित्यमेव प्रसीद प्रभो वानरेन्द्रो नमस्ते। नमस्ते महासत्त्ववाह्वाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं। नमस्ते परिभूतसूर्याय तुभ्यं नमस्ते कृतामर्त्यकार्याय तुभ्यं। नमस्ते सदा ब्रह्मचर्याय तुभ्यं नमस्ते सदा वायुपुत्राय तुभ्यं। नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यं। नमस्ते सदा पिङ्गळाक्षाय तुभ्यं नमस्ते सदा रामभक्ताय तुभ्यम्। हनुमद्भुजङ्गप्रयातं प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मन्त्यः। पतन्नस्ततोऽपि प्रमुक्ताघजालो सदा सर्वदा रामभक्तिं प्रयाति।